नमो उग्राय च भीमाय च नमो अग्रे वदाय च दोरे वदाय च नमो अग्रे च हनीयते च नमो क्षे नमस्काराय नमः शंभवे च मयोगवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तेज्याय च गौर्याय च नमः वार्याय च नमः आकार्याय च लाद्याय च नमः षष्ट्याय च वरेण्याय च नमः सिगत्याय च प्रभा स्वाहा नमः ईड्याय च प्रवत्याय च नमः क्लीं शिवाय च क्षेणाय च नमः कवर्धिने च मदस्ते च नमो गोष्ट्याय च गिर्याय च महतल्प्याय च काट्याय च कट्वरेष्टाय च नमो आहरय्याय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्काय च रित्याय च नमो ऊर्व्याय च सौर्याय च नमः पर्ण्याय च पर्णसत्याय च नमो गुरमाणाय च विघ्नते च नमः आख्यदते च केभ्यो देवानागुणुदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिरतेभ्यो नमः आमीवत्के स्वाहा द्रापे अंधसस्पदे दरिद्रन्नेन लोहिता येषां पुरुषाणां येषां पशूनां मा रोमो ए किञ्चनाम मत्स्वाहा याते रुद्रशिवातनो शिवा विश्वाः देशे शिवा रुद्रस्य देशे इमागो रुद्राय तपसे कपद्दिने क्षेत्रीराय प्रबलामहे मतिं यथा नशमसद्विपदे चतुष्पदेवि पुस्तग्रामे अस्मिन्नादुरग्य स्वाहा रुडानो रुद्रोधनामे स्कृति क्षेत्रीराय नमसा विधेमते यच्छन् जयोश्च मुनुराय जय पिता ततश्चावतो रुद्रप्रणीतौ स्वा मानो महान्तमुदमानो भगमानो क्षन्तमुदमानो क्षितं मानो वदे पितरं मोदमातरं प्रियामानस्तनुवो रुद्रनेरिशस्व मानस्तोके तनयमान आयुष्मानो गोषुमानो श्वे वीरान्मानो रुद्रमानतोमधे नविष्मन् नमसा विदेवते स्वाहा आरात्ते गोग्नमुदबोर्षिग्ने क्षेत्रीराय सुन्दमस्मेते अस्तो रक्षातनोदितदेव ब्लोकिराजनशन् द्विवधा स्वाहा त्वये श्रुतङ्गत्तसदङ्गिवान् मृगं न भीमोपात्तमग्रं पुराजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्यो बन्धुसेना परिणो रुद्रस्य हेतर्वणत्वमनित्वेषस्य दुर्मदनगायोः अवस्थितामध्यसर्षणेभ्यस्तु तनयायमृडय स्वाहा नीरष्टमशिवतम शिवोरस्मया परमे वृक्षायुतं नितायकं बिम्बसानाथरविनाकुण्डिप्रदाके विकिरदिर्गोहि धर्मस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोग्यमस्मन्यो बन्तुदा स्व सहस्राणि सहस्रदा बाहुस्तव हेतयः तासानीशा न भगवः पराचे नामका कृतिस्व सहस्राणि सहस्रजो ये रुद्रादिभूम्यां तेषागुं अस्मिन्नात्यर्णवे भवादे तेषागुं सहस्रयोजने वदन्ना स्वाहा नीलग्रीवाच दिगण्ठाः शर्मादाक्षमासनाः तेषागुं सहस्रयो वदन्ना स्वाहा नीलग्रीवाच दिगण्ठादिवगं रुद्रावश्रिताः तेषागुं स्वाहा ये वृक्षेषु स्पिङ्गलानीलग्रीवाविलोहिताः तेषागुं सहस्रयो वदन्ना स्वाहा ये भूतानामधिपतयो शिखासक्तभद्रिणाः तेषागुं सहस्रयो स्वाहा ये अन्येषु विद्यं दिवात्रे शिवलोचनानां तेषागुं सहस्रयोजने स्वाहा ये पथापतिरक्षयभृता युविदाः तेषागुं सहस्रयोजने स्वाहा ये तीर्थानि प्रचरन्ति सुगावन्तो शृङ्ग्याः तेषागुं सहस्रयो स्वाहा ये एतावन्तश्च भूयागुं तच्छो रुद्राणस्ते तेषागुं स्वाहा नमो रुद्रेभ्यो ये पृथिव्या ये शामन्दरिषमस्तेभ्यो चेतशोदे नमस्ते नमो दुदेयं दुष्मायश्च नाभ्येषितं गोदं वेदना विस्वाहा नमो रुद्रेभ्यो ये अन्तरिक्षे ये शाम्बा तैषमस्तेभ्यो दशप्राचेतस दक्षिणादिशप्रदे चेतशोदे चेतशोस्वास्तेभ्यो नमस्ते नो दुष्मायश्च नाभ्येषितं गोदं नमो रुद्रेभ्यो ये दिव्येषाः मनुष्यमिषमस्तेभ्यो दशप्राचेतस दक्षिणादिशप्रदे चेतशोदे स्वास्तेभ्यो नमस्ते नामरें तदेयं दुष्मोश्च नास्ते गोदंबे ददा विस्वाहा आदित्यात्मने श्रीरुद्राय दत्नः अग्निश्च मे गन्मश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौ चक्वरे रङ्गुले ओदिश्च मे यज्ञेन कल्पस्तादुश्च मे सावच मे स्तोमश्च मे यश्च मे दीक्षा रुद्रश्च मे वृतञ्च मे होरात्रयो वृत्याव्रात्रतन्त्रे च मे यज्ञेन कल्पेताग् स्वाहा श्री रुद्राय हर नमः पार्वती पतये हर महादेव। Thank you very much. Slowly we'll get it. Let's take next round of sponsors. Dear sponsors, we are getting for everyone, so we no need to hurry.
as much as squeeze and sit around the Havan Kund so we can accommodate everyone. Ababa. Krishna, Krishna, Krishna. Another about Ashmaja me Vrittikangale Girishcha me Parvadashcha. Hare Hare Hare. अनेन पंचमकृत दिव्यमंगल समर्यायागाज्य प्रदानेन भगवान् सर्वदेवात्मकः हालाहलगरलभूषणः गोविन्दपूजितचरणारविन्दः आताम्रलोलनयनः श्रीशैलशिखरपावनः रुद्राक्षमालाधरणः श्रीनीललोहितप्रेयताम् हे नीलकण्ठ हे निर्मलगात्र हे नित्यवत्सा हे नित्यानंद हे नीललोहित रुद्र हे समस्त जनरक्षक हे सकल कार्य जयप्रदा. So anybody given $1,000 and above, this is the last chance for doing the Havan. Anybody donated $1,000 and above, please come forward. If you have not done it right now, still you can do it. Still you can do it. Any donations, $1,000 and above, please be in the line and we will be doing the Havan right now. Anybody thousands and above, if you have not done it yet, this is once in a lifetime. Once in a lifetime, please be in the line and we will be doing the Sankalpa, the final Sankalpa. This will be the final Havan for 1,001 and above. If you have missed any sponsors, please. Devotees, if 1,000 above sponsors are here, please line up. We have Please, thousands and more above rounds. sponsors, please. This is the last chance. So we have more rounds. No Last worries. chance But for if the you are Havan, here, please. Anybody wants to do the Havan, please come forward. This is the last chance. Any sponsor, 1,001 and above. Parvati Padaye. Anybody who have missed, please. All the sponsors when we recite Swaha, we are for the Ahutis to the Havan. This is the last sponsorship call for Havan, please. If you want to do Havan and sponsor still, if you have not done it, you can do it right now and be in the line. Hara Hara Mahadeva. Om Namo Bhagavate Rudraya. Om Namaste Rudramandravate. नमस्ते सुब्रह्मण्ये बाहुभ्यामुदये नमः स्वाहा या देशश्रीमदमाशकं भगवते नमः शिवाजगव्यानाथपदजानो रुद्रमणस्वाहा या मे रुद्रशिवा तन्नो रघोरापापकाशिनी दयानस्तटवासन्तव या गिरिशन्दाभिजाकशी स्वाहा या विषज्ञेशन्दहस्ते विभर्षस्तवे पुरुषर्जगत् स्वाहा शवेन वचसा त्वागिरिशाच्छा वदामसि धानः सर्वमिज्जगदेक्ष्वकं सुमनासत् स्वाहा आध्यवोदधिभक्ता प्रथमो दैव्योऽभिषगे धान्य स्वाहा संव्यस्ताम्बरो अनन्तमपृष्वमङ्गलः ये क्षेमान् रुद्राभितो दक्षश्रुता सह च सोमेषाम्भेन जीमहे Please, all the sponsors, please go forward and there will be a line and we will be doing all the sponsors. The Havan for all sponsors. Please, anybody in 1,000. Yeah, right there. नमस्ते स्वामिधायानानुदानि षट्कवे उभाभ्यां तदे नमो बाहुभ्यां तदङ्गरे
परिदे धर्मणो हेति अस्माद्रक्ति विश्वदाः थोयि विधिष्ठारे स्मृतिधेहि नमो हिरण्यवाहवे सेनाज्ञेशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः प्रशोणात्मतये नमो नमः सत्यञ्जनाय प्रथेमदेवधीनाम् पतये नमो नमो हरिकेशायोपवेदने पुष्टानां पतये नमो नमो भवस्य हेतिर्गणां पतये नमो नमो रुद्रायानुदामिने क्षेत्राणां पतये नमो नमः सूतायात्यात्मनानां रोहिराय सवदये रक्षाणां पतये नमो नमो धनेवाञ्जाय कक्षाणां पतये नमो नमो भवदनेवान्वस्वदायोषधीनां पतये नमो नमो उच्चैर्घोषाय कृतगते स्वाहा व्याधिनीनां पतये नमो नमः सुभाय स्वेनानां पतये नमो नमः संकीर्णेश्वरेश्वराणां पतये नमो नमः उच्चते परिपच्यते स्वायुनां पतये नमो नमः जयते परिचरायाज्ञानां चिदात्मभ्योष्टदां पतये नमो नमः श्रद्धर्तञ्जनभ्यः प्रकृतानां पतये नमो नमः स्तेषणे गिरिजराय पुरञ्चानां पतये नमो नमः ईश्वरभ्यो धन्वाभ्यश्च नमो नमः आदन्वानेभ्यः प्रतिधानेभ्यश्च नमो नमः आगच्छद्भ्यो शयानेभ्यश्च नमो नमः सुमद्भ्यो जाग्रभ्यश्च नमो नमः ष्टिष्ठभ्यो रामभ्यश्च नमो नमः सभाभ्यः सभावतिभ्यश्च नमो नमः श्रेभ्यश्च वदिभ्यश्च नमो नमः व्याधिनीभ्यो विधिनीभ्यश्च नमो नमः गणाभ्यश्च मणिभ्यश्च नमो नमः वृक्षेभ्यो वृक्षवदिभ्यश्च नमो नमः प्राणवदिभ्यश्च नमो नमः गणेभ्यो गणवदिभ्यश्च नमो नमः विरूपेभ्यो शरोपेभ्यश्च नमो नमः महद्भ्याक्षलकेभ्यश्च नमो नमः दिभ्यो गणेभ्यश्च नमो नमः देभ्यो स्पर्शभ्योर्धकारेभ्यश्च नमो नमः मकुलालेभ्यः कर्मालेभ्यश्च नमो नमः पुज्यष्टेभ्यो निशानेभ्यश्च नमो नमः वेदभ्यो धकभ्यश्च नमो नमः वेभ्यः शनिभ्यश्च नमो नमः स्वाहा नमो भवाय रुद्राय नमः शर्वाय नमः नमो नीलग्रीवाय जदिगड्ढाय नमः कवर्धने जव्युक्तकेशाय नमः सहस्राक्षाय च वर्षीयते नमो वृद्धाय संवर्धाय नमो अग्रियाय प्रथमाय नमः आश्रयाय नमः शीघ्रियाय दीर्घाय नमः ऊर्ध्याय चास्वन्याय नमः शोलस्याय स्वाहा नमो ज्येष्ठाय निष्ठाय नमः पूर्वजाय नमः मध्यमाय नमः मेधाय नमः निघ्याय बुद्धियाय नमः सौभ्याय श्लोक्याय सामसाज्ञाय नमः वृक्षाय नमः श्रवाय प्रदिश्रवाय नमः आतुषेनाय जागृताय नमः शूराय नमः विद्युते नमः वर्मिने नमः रोहिणे नमः बिल्बिने नमः वजने नमः शुकाय नमो लभ्याय हरण्याय नमो धट्टवे नमो निशामि नमो धूलाय प्रहिदाय नमो निशंकिने देशदेवने नमस्तेक्षणे सरेताय धने नमः स्वामिधाय सुधर्मणे नमः शुद्धाय वृद्धाय नमः कान्त्याय कूप्याय जात्याय नमो दशाय जार्ष्याय नमो मेघ्याय जित्याय नमो ईध्याय जागप्याय नमो मात्याय रेश्म्याय नमो नास्तव्याय नमः सोमाय रुद्राय नमः स्थाप्राय जारुणाय नमः शक्ताय नमः सुमने नमो उग्राय भीमाय नमो अग्रेवधाय नमो रेवधाय नमो हत्रे नहीयसे नमो वृक्षेभ्यो शंभरे नमोभरे नमः शंकराय नमस्कराय नमः शिवाय समुद्राय नमः स्तेत्याय गौर्याय नमः पार्याय धावार्याय नमः प्रवणाय चौतरणाय नमः आदार्याय धालार्याय नमः सत्याय वेन्याय नमः सिगत्याय नमः प्रवाक्याय स्वाहा नमस्ते नमस्तल्प्याय जगेत्याय लोक्याय सोलप्याय नमः ऊर्ध्याय सूर्याय नमः पर्याय नमः सत्याय नमः ब्रह्माणाय जाभिघ्ने नमः आक्षिरे पंचेते नमः अक्षिरेभ्यो देवानागमहृदयेभ्यो नमः विक्षेणकेभ्यो नमः विजन्मकेभ्यो नमः आंग्रहेभ्यो नमः आमीवकेभ्यो स्वाहा द्राव्येन्द्रस्त्रेद्रवीरलोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां जनामः स्व याने रुद्र शिवा प्रो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयालो मनसीमसे इमां रुद्राय नमसे वर्धिने क्षेत्रीराय प्रभराहे मदिन्यथा शमसद्दिवदे चतुष्पदे विश्वपुष्टग्रामे रस्मिन्नादुरग्विस्व विडानो द्रोदनो मेस्मिन् क्षेत्रीराय नमसाय धेवदे छन्दयोः समनदाय देवदानदस्या नवरुद्रप्रणीतौ मानो महान्तमुतमानो भगवान् क्षन्तमुतमानो
क्षितं मानो भेप्यदर्मोर्मार्गप्रियामान् सकलोर्द्रवीर्ष स्वाहा मानस्तोके वीरान् मानोर्द्रभावचौलीरः पुष्पभागदेवते स्वाहा आराधने गौग्धवर्मोर्षट्टे क्षेवीराय सुप्रमस्मेने स्तो रक्षान्नादिजनेव भोक्षधान शर्मणि चतुर्भुजः स्वाहा समेशनकर्णसदैवान् प्रकण्डभेवो वहातुग्रं विडादरिद्रे दृष्टवानो अग्निते स्मृतिमुद्सेना हरिणोर्दृश्य हेरवणं प्रवरे पेशस्सुद्रमजनकार्योः स्थिराभगवद्भ्यस्तदक्षिणे स्तोकाय कल्याणमय स्वाहा नमस्ते सुभगवाः यास्ते दासरो हेदयोन्यमस्पते वन्दुधा स्वाहा तवयेनयः दासामीशाम भगवत्प्राचीनामधामधि स्वाहा अस्मिन् महत्यर्भवेन्द्रक्षेपमाधि धर्मानन्दमधि स्वाहा नीलग्रीवासुनिगन्धाः सर्वार्थः क्षमाचराः स्वाहा नीलग्रीवासुनिगन्धाः स्वाहा देशामुद्धासयोदे धर्मानन्दमधि स्वाहा ये वृक्षे तस्मिन् जना नीलग्रीवायोगिनाः देशामुद्धासयोदे धर्मानन्दमधि स्वाहा ये भूतानामधिपतयो शिवासक्तिमन्दिरः देशामुद्धासयोदे धर्मानन्दमधि स्वाहा ये अन्ये विविधतिमात्रे विरोधनाय इंद्रश्चमे सोमश्चमे इंद्रश्चमे सविनाशमे इंद्रश्चमे सरस्वतीश्चमे इंद्रश्चमे भूषाचमे इंद्रश्चमे बृहस्पतिश्चमे इंद्रश्चमे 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 वरुणश्चमे इंद्रश्चमे त्वत्ताचमे इंद्रश्चमे भागाचमे इंद्रश्चमे विष्णुश्चमे इंद्रश्चमे शिवश्चमे इंद्रश्चमे मरुतश्चमे इंद्रश्चमे विश्वेश्चमे देवालयश्चमे अंतरिक्षश्चमे इंद्रश्चमे द्यौश्चमे इंद्रश्चमे यशश्चमे इंद्रश्चमे मूर्धाचमे इंद्रश्चमे प्रजापतिश्चमे इंद्रश्चमे स्वाहा हर नमः All the sponsors repeat. Adityatmane Shri Rudraya Idam Namama Har Namah Parvati Padare. Thank you very much. Please slowly you can get up. Next round of sponsors. Please. Don't need to worry, every sponsors will get the participate in the Havan. Everyone will get the chance. So there is no need to panic. Everyone get. Slowly we will do it. If it will take little more time also, we don't need to worry about that. अनेन दिव्यमंगल होमेन भगवान् सर्वदेवात्मकः ईशवा ईशाध्यष्टसिद्धिदः ईक्षणसृष्टाण्डकोटिः ईषणत्रयरहितः इति बाधा विनाशः पुनः ईप्सितार्थप्रदायकः श्री ईशानरुद्रः प्रेयताम्। हे ऐकाररूप, हे ईश्वर, हे ऐन्द्रजित, हे ऐक्यप्रदा, हे ईशानरुद्र, हे सकलकार्य जयप्रदा। वाचामगोचरमणि करुणस्वरूपं वागीश विष्णुसुरसे प्रसादपीठम्
वामेन विग्रहवदेन सलक्षणं One person. वाराणसी Person. Sponsor. Single sponsor. All good. No, you couldn't. All right, yes. One more bowl here, please. After the drinks. One more here. Kamil, right, definitely. Beautiful left. Okay, can I get Hello. Again, we are doing the Havan for the sponsors, $1,000 and above. $1,000 and above. If you have not done the sponsorship, still you can do it. And we have a table in the front, or you can call, talk to us. We will be making arrangement for all the sponsors to have the Havan. This is once in a lifetime. This is one in the lifetime Havan called Maharudra Havan, and please be part of it. Anybody thousands and one and above, if we have not done the Havan, please come forward and let us know. Still we are opening for sponsorship. इदं विष्णुरवितक्मे त्रेधानि ददे पदं समूढमस्य भागुं सुरे. Sponsors, listen here. Okay, attention please. When you heard Swaha, when we recite Swaha, you have to offer the ahutis to the Havan Kund. Only when you heard Swaha. Krishna, Krishna, Krishna. Vidya. Kirti. Vidya. பரவாயில்ல नमस्ते सुब्रह्मण्यभगवतो वैष्णवे नमः नमस्ते स्तुतमने बाहुभ्यापतमे नमः श्रीकृष्णनामं भगवते नमः शिवासरभ्याय नमः स्वाहा याते शिवातनो घोरापापनाशिने दयानस्तनवासन्तमया कृष्णाभिषेके स्वाहा यामिषुन्द्रे संगहस्ते विवस्ते शिवान्दरे तदाकुर्मा श्रीपुरुषन्दे स्वाहा शिवे नमस्सात्वागे साक्षापदामसे एकानस्तममिचेतरेक्ष्मगो सत्स्वाहा अर्थमोदितवर्तामसमोदेव्यो विषका अहेवश्च सर्वान् जम्बयन् सर्वाश्रयामधान्यस्व असौर्यस्ताम्रो अन्नदमप्रस्य मङ्गलः ये क्षेमागोरगुराभितो रक्षसुदासा सुशोभे शाकुमेधीमहे स्वाहा असौर्योऽवसर्पदनीलग्रे गोविलोहिनः उदयनं गोपात्रशन्नुदहाद्यः उदयनं विश्वाभूतानि सतश्चोदयाति स्वाहा नमो अस्तुनीलग्रीवाय सहस्राक्षाय मेरुषे असौर्यस्य सत्त्वा मोहन्तेभ्यो नमः स्वाहा प्रपञ्चधर्मसूर्योगास्ति देहसैषमपराधा भगवोपस्वाहा अवदत्ततस्वगं सहस्राक्षरेषु ते निषेधशल्यानामघा शिवो सुमनामस्वाहा दिव्यचन्दनं कपर्दिनाविशल्योपाणवाकुमुदा अनेशन्नशेषवापुरस्तरि शङ्कते स्वाहा याते विष्णुमाते भगवोदयस्मान् विश्वदस्तमयक्ष्मयापतिर्भुज स्वाहा नमस्ते अस्वायुधायानाथदाय विष्णवे उभाभ्यां तदे नमो बाहुभ्यां तव धर्मणे स्वाहा परिदेशन्मनो हेतदस्मान्नोक्त विश्वतः अथो येषु तिस्तवारे अस्मन्निधे हितकृत स्वाहा नमो हिरण्यवाहवे सेनान्ये ऋषाजपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय कृषेमदेव सेनां पतये नमो नमो वृषाभिव्याधिनेनानां पतये नमो नमो हरिकेशायोपवीदने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय नागिने क्षेत्राणां पतये नमो नमः सूदायां च यवनानां
पदये नमो नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रेवाणिजाय कक्षाणां पदये नमो नमो भवन्तये मौलिकस्तुताय उषधीनां पदये नमो नमो उच्चैर्घोषाय क्रन्दे देवतेनां पदये नमो नमः कृष्णवेदाय धावते सत्त्वनां पदये नमः स्वाहा नमः सहमानाय व्याधिनां पदये नमो नमः कृतुहाय शङ्करे स्तेनां पदये नमो नमो शङ्करे कृतिपदे पदये नमो नमो वञ्चदे परिवञ्चदे स्थापदये नमो नमो निचेदे परिचरायावण्यानां पदये नमो नमः सुगादिभ्योदिगागुं सद्योपस्तका नमो नमो सिंहभवने कञ्चनव्यप्रगतानां पदये नमो नमो स्नेहजने गिरिचराय कुलञ्चानां पदये नमो नमः ईशमद्भोदनगादिभ्यश्च नमो नमः व्यप्रगतानेभ्यश्च नमो नमः आयच्छद्भ्यो विदुषेभ्यश्च नमो नमो सेभ्यो विद्येभ्यश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च नमो नमः स्वपन्भ्यो शिष्टभ्यो धावद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः श्वेभ्यो श्वपतिभ्यश्च नमो नमः स्वाहा नमः व्याधिनेभ्यो विद्येभ्यश्च नमो नमः गुणावित्रकमदेभ्यश्च नमो नमः कृत्सेभ्यो नमो नमो राधेभ्यो राधपतिभ्यश्च नमो नमः गणेभ्यो गणपतिभ्यश्च नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः चुलकेभ्यश्च नमो नमः रथेभ्यो रथेभ्यश्च नमो नमः रथेभ्यो रथपतिभ्यश्च नमो नमः सेनाभ्यश्च नमो नमः क्षत्रुभ्यः सङ्ग्रहेभ्यश्च नमो नमः सख्यभ्यो रथकारेभ्यश्च नमो नमः कुलाकर्मारेभ्यश्च नमो नमः पुण्यश्चेभ्यो निषादेभ्यश्च नमो नमः शिखरभ्यो भगवद्भ्यश्च नमो नमः श्वनेभ्यश्च नमो नमः श्वाभ्यश्वपतिभ्यश्च नमो नमः स्वाहा नमो भवाय च रुद्राय नमः शर्वाय च पशुपतये नमो नीलग्रीवाय च श्रीकण्ठाय नमः कवर्धने च विप्रदेशाय नमः सहस्राक्षाय नमो गणेशाय च शिवविष्टाय नमो मेढुष्टमाय च शमदे नमो हस्वाय च वामनाय च नमो बृहते च वृषीयसे नमो बुद्धाय च संवृद्धने नमो अग्र्याय च प्रथमाय च नमः आशवे च नमः शीघ्रयाय च शेभ्याय च नमो ऊर्म्याय च वस्वन्याय च नमः श्रोतस्याय च द्वेभ्याय च स्वाहा नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोभ्याय च क्षेम्याय च नमो वर्याय च कल्याय च श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रदेशवाय च नमः आशुषेणाय च चतुर्धाय च नमः शूरविन्दरे च नमो वरिमणे च वरोधिने च नमो विलमने च कवचने च नमः श्रुताय च श्रुतसेनाय च स्वाहा नमो दुर्भ्याय च हरण्याय च नमो निष्ठवे च प्रमृषाय च नमो दूताय च पदेवाय च नमो निषङ्गणे च श्रुतिमते च नमः श्रीशेषवे च ऋतने च नमः स्वायुधाय च सुधर्मणे च नमः श्रुत्याय च पच्चाय च नमः काट्याय च नेप्याय च नमः सोद्याय च दस्याय च नमो नाप्याय च वैशन्दाय च नमः कोप्याय च हत्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो ऐन्द्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वात्सव्याय च वात्सवाय च स्वाहा नमः सोमाय च रुद्राय च नमः तामराय च अरुणाय च नमः शङ्गाय च वसुदये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च मीयसे च नमो हरिकेशेभ्यो नमः स्वाहाय नमः शुम्भवे च योभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शुभ्राय च नमः तीर्थ्याय च गोल्याय च नमः पाद्याय च आराध्याय च नमः प्रतरणाय च उत्तरणाय च नमः आद्याय च माद्याय च नमः षष्ठ्याय च धेन्याय च नमः सिकत्याय च प्रवाक्याय च स्वाहा नमः हिरण्याय च प्रवच्याय च नमः किलोक्षणाय च क्षेणाय च नमः कवर्धने च वनस्पते च नमो गोष्ठ्याय च लक्ष्याय च नमः स्तल्भ्याय च गेख्याय च नमः जगन्परेष्ठाय च नमो धैर्याय च नवेष्प्याय च नमः पारंसव्याय च रदस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च ओलप्याय च नमो ऊर्व्याय च सूर्याय च नमः पर्ण्याय च प्रणशद्याय च नमो भगर्माणाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्रेभ्यो कुंभयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः स्वाहा नीललोहिता येषां पुरुषाणां येषां पशूनां माधेर्मा रोमो येषां किञ्चनां स्वाहा याते रुद्रशिवा नमः शिवा विश्वाः वेचते शिवा रुद्रस्य वेचते ज्ञानौरजीवसे स्वाहा इमां रुद्राय तपसे कवर्तिने क्षयद्वीराय प्रभयामहे मध्यं यथा नशमसत्विपदे चतुष्पदे विश्वं पुष्टग्रामे अस्मिन् नाम स्वाहा रुद्रोतनामे सुरे क्षयद्वीराय नमः सारदेवते यच्छ जयो गुणदाय देवदादशामतवरुद्रप्रणीतौ स्वाहा मानो महान्तमदमानो भगवानो क्षतमदमानो क्षितं मानो वदेपितरं मोदमातरं प्रियामानः तनमो रुद्रवीरश स्वाहा मानस्तोकेतन येमानादिशमानो गोशमानो श्वेशुरीर्षः वीरामानो रुद्रभां दोदेन विष्पन्तो नमसाविदेवते स्वाहा आरात्ते गोम्भवदवोशङ्घे क्षयद्वीराय नमस्मे दे अस्तु रक्षादिमगदेव प्रोक्तिराजनशमयच्छ दुबलः स्वाहा
सहस्राणि सहस्रनामा होमोत्सव हेतयः तासामीशानो वैवप्राचीनामुखाकृति स्वाहा सहस्राणि सहस्रशोये रुद्रादिभूम्या तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा अस्मिन् महच्चरणवे प्रक्षे भवादि तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा नीलग्रीवासदिगन्ताः शर्वातः क्षमातराः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा नीलग्रीवासदिगन्तादिवगुं रुद्रापश्यताः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये वृक्षेषु स्थितिरानीलग्रीवालोहिताः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये भूतानामधिपतयोषिकासकवर्तिनः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये अन्येषु विद्येषु विपदोजनाः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये पथापदक्षयैलव्रालिविधः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये तीर्थानि प्रदलत्रकावन्तोषिङ्गिनः तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा ये एकान्तश्च भूयागुंश्च विशोरुद्राविडस्थिरे तेषागुं सहस्रयोजने विधर्मान्तर्मसि स्वाहा नमो रुद्रेभ्यो ये पृथिव्यां येषामुन्नविषवस्तेभ्यो दशप्राचेदश दक्षिणादश प्रदेशेदशोले चेदशोद्रासेभ्यो नमस्ते नोडयन्दुरे विश्वायचनोन्वेक्षितं भोजं वेददामि स्वाहा नमो रुद्रेभ्यो ये अन्तरिक्षे येषां वातैषवस्तेभ्यो दशप्राचेदश दक्षिणादश प्रदेशेदशोले चेदशोद्रासेभ्यो नमस्ते नोडयन्दुरे विश्वायचनोन्वेक्षितं भोजं वेददामि स्वाहा नमो रुद्रेभ्यो ये येषां दशविषवस्तेभ्यो दशप्राचेदश दक्षिणादश प्रदेशेदशोले चेदशोद्रासेभ्यो नमस्ते नोडयन्दुरे विश्वायचनोन्वेक्षितं भोजं वेददामि स्वाहा आद्यात्मने श्रीरुद्राय नमः अगुंजश्च मे रश्मिश्च मे आभ्यश्च मे देवश्च मे आगुंजश्च मे दयाश्च मे इन्द्रवादिश्च मे मैत्रावरुणश्च मे महाश्वरश्च मे प्रदेप्रस्थानश्च मे शुक्रश्च मे मन्थितमाग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानश्च मे रुद्रग्रहाश्च मे विराजिराश्च मे इन्द्राग्रश्च मे वैश्वदेवश्च मे तृतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौषश्च मे वाग्देवतश्च मे हारियोधनश्च मे स्वाहाश्च मे and sponsors. आदित्यात्मने श्री रुद्राय इदन्न मम हर नमः पार्वती पतये. Thank you very much all the sponsors. Please slowly you can get up. Let's the next round sponsors. All of you know that these kind of Maharudrams have different kind of work, hard work, arrangement, and also the other way, unless you have the Ritvix, you cannot make this event. 121 priests can recite the Rudram, then only Maharudram happens. So we got around the states of Nebraska, we got a lot of retreats. They helped us to complete this Maharudram. So we are going to give the last 11th round of Ahutis, the Homam for the retreats. So any sponsors you are still waiting for Havan? So next 3 rounds we are giving to opportunity to the sponsors. So the last round of the Havan will be going to be Ritviks are performing the Havan. So I request any sponsors, please join next 2 more rounds.